गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं पञ्चमस्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं पितरि सम्प्रवृत्ते तदनुशासने वर्तमान आग्निद्रो जम्बूद्वीपौकसः प्रजा औरसवध धर्मावेक्षमानः पर्यगोपायत् स च कदाचित् पितृलोककामः सुरवरवनिता क्रीडाचल द्रोण्यां भगवन्तं विश्वसृजां पतिम् आवृत परिचर्योपकरण आत्मैकाग्र्येण तपस्वी आराधयां बभूव। तदुपलभ्य भगवानादिपुरुषः सदसि गायन्तीं पूर्वचित्तिं नाम अप्सरसम् अभियापयामास। सा च तथाश्रमोपवनम् अतिरमणीयं विविधनिबिड विटपि विटप निकर संश्लिष्ट पुरटलतारूढ स्थलविहङ्गममिथुनैः प्रोच्यमानश्रुतिभिः प्रतिबोध्यमान सलिलकुक्कुट कारण्डव कलहंसादिभिः विचित्रम् उपकूजित अमलजलाशय कमलाकरम् उपभभ्राम। तस्या सुललितगमन पदविन्यास गतिविलासायाश्चानुपदं कणकणायमान रुचिरचरणाभरणस्वनम् उपाकर्ण्य नरदेवकुमारः समाधियोगेनामिलितन यननलिनमुकुलयुगलम् ईषद्विकचय्य व्यचष्ट। तां ये वा विदूरे मधुकरीं इव सुमनस उपजिघ्रन्तीं दिविज मनुज मनोनयनाह्लाददुःखैः गतिविहारव्रीडा विनयावलोक सुस्वराक्षरावयवैः मनसि नृणां कुसुमायुधस्य विदधतीं विवरम् निजमुखविगलितामृतासव सहासभाषणामोध मदान्ध मधुकर निकरोपरोधेन द्रुतपदविन्यासेन वल्गुस्पन्दन स्तनकलश कभरभाररशनां देवीं तदावलोकनेन विवृतावसरस्य भगवतो मकरध्वजस्य वशमुपनीतो जडवधीति होवाच। का त्वं चिकीर्षसि च किं मुनिवर्यशैले मायासी कापि भगवत्परदेवतायाः विज्ये बिभर्षि धनुषि सुहृदात्मनोर्ते किं वा मृगान् मृगयसे विपिने प्रमत्तान्। बाणाविमौ भगवतः शतपत्रपत्रौ शान्तावापुङ्करुचिरौ वातिदिग्मधन्तौ कस्मै युयुङ्क्षसि वने विचरन्न विद्मः क्षेमाय नो जडधियां तव विक्रमोऽस्तु। शिष्या इमे भगवतः परितः पठन्ति गायन्ति साम सरहस्यमजस्रमीशम् युष्मच्चिका विलुलिताः सुमनोभिवृष्टिः सर्वे भजन्ति ऋषिगणा इव वेदशाखाः।
वाचं परं चरणपञ्चरतित्तिहीनां ब्रह्मन्नरूपमुकरां शृणवाम तुभ्यं लब्धा कदम्बरुचिरङ्गविटङ्कबिम्बे यस्यामलातपरिधिः क्वच वल्कलं ते किं संवृतं रुचिरयोर्द्विजशृङ्गयोस्ते मध्ये कृशो वहसि यत्र दृशिः श्रिता मे पङ्कोरुनः सुरभिरात्मविशानयीदृग् येनाश्रमं सुभगमे सुरभीकरोषि लोकं प्रदर्शय सुहृत्तमतावकं मे यत्र त्ययित्तं उरसावयवावपूर्वौ अस्मद्विदस्य मन उन्नयनो बिभर्ति भगवद्भुतं सरसराससुधादिवक्त्रे कावात्मवृत्तिरदनाधाविरङ्गवाति विष्णोः कलास्यानिमिषोन्मकरौ च कर्णौ उद्विग्नमीनयुगलं द्विजपङ्क्तिशोचिः आसन्नभृङ्गनिकरं सरयिन्मुखं ते योऽसौ त्वया खरसरोजहतः पतङ्गो दिक्षु भ्रमन् भ्रमत ये जयते अक्षिणी मे मुक्तं न ते स्मरसि वक्रजटावरूतं कष्टो निलोहरति लम्पट ये शनीवीम् रूपं तपोधनतपश्चरतां तपोग्नं ह्येतत्तु केन तपसा भवतोपलब्धं चर्तुं तपोर्हसि मया सह मित्रमह्यं किं वा प्रसीदति स वै भवभावनो मे न त्वां त्यजामि दयितं द्विजदेवदत्तं यस्मिन् मनो दृगपि नो न वियाति लग्नं मां चारुशृङ्ग्यर्हसि नेतुम् अनुव्रतं ते चित्तं यतः प्रतिसरन्तु शिवाः सचिव्यः। श्रीशुक उवाच इति ललनानुनयाति विशारदो ग्राम्यवैदग्ध्यया परिभाषया तां विबुधवधूं विबुधमतिरधिसभाजयामास सा च ततस्तस्य वीरयूतपतेः बुद्धिशीलरूपवयः श्रेयोधार्येण पराक्षिप्तमनाः तेन सह अयुतायुतपरिवत्सरोपलक्षणं कालं जम्बुद्वीपपतिना भौमस्वर्गभोगान् बुभुजे तस्यामुहावात्मजान् स राजवराग्निध्रो नाभि किं पुरुषहरिवर्ष इलावृतरम्यक हिरण्मय कुरु भद्राश्वकेतुमाला संज्ञान् नवपुत्रान् अजनयत् सा सोत्वात सोतान्नभानुवत्सरं गृह एवापहाय पूर्वचित्तिर्भूय एव अजं देवम् उपतस्ते आग्निध्रसुतास्ते मातुरनुग्रहाद् औत्पत्तिकेनैव संहननबलोपेताः पित्रा विभक्ता आत्मतुल्यनामानि यथा भागं जम्बुद्वीपवर्षाणि बुभुजुः
आग्नेद्रुराजा अतृप्तः कामानाम् अप्सरसं येवानुदिनम् अधिमन्यमानः तस्याः सलोकतां श्रुतिभिरभारुन्ध यत्र पितरो मादयन्ति सम्परेते पितरी नवभ्रातरो मेरुदुहितृः मेरुदेवीं प्रतिरूपां उग्रधं श्रीं लतां रम्यां श्यामां नारीं भद्रां देववीतिम् इति संज्ञानबोधवहन्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे आग्नेत्रवर्णनं नाम द्वितीयोऽध्यायः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।